सर्वेभ्यः साहित्यरसिकेभ्यः सरस्वती समुपासकेभ्यो नमो नमः। संस्कृतभाषायाः संस्कृतसाहित्यस्य च कश्चन नवोत्थानकालोऽयं सम्प्रति प्रवर्तते। विशेषतः संस्कृतपत्रकारितायाः यादृशः विकासः विंशशतके साम्प्रतिके च एकविंशतमे शतके संजातः संजायते च तेन संस्कृतसाहित्ये बहवः नवाचाराः नवीनाः प्रयोगाः समुपजायन्ते, नवीनाः विधाः परिकल्प्यन्ते। संस्कृतभाषा विषयिण्यः संस्कृतभाषा समुपनिबद्धाः काश्चन पत्रिकाः मत्पुरतः विलसन्ति। तेषु कथासरिन्नाम्नी पत्रिका वर्तते। अत्यन्तमेव महनीया अद्वितीयैव पत्रिकेयं वर्तते। प्रायशः 20 वर्षेभ्यः इयं कथासरित् अनवरतं समुच्छलन्ती प्रवहमाना च विलोक्यते। कथाभारती इति संस्था कोलकातातः कथासरित् प्रकाशयति। संपादकौ स्तः अस्याः पत्रिकायाः वनमाली विश्वालः, नारायणदासः, सह संपादको वर्तते राकेशदासः, प्रबंध संपादको वर्तते जयदेव दिंडा। प्रतिसमुच्छलनं प्रतिप्रवाहं वा नूतनं पन्थानं शयति, नवीनं दिक्परिवर्तनं कुरुते कथासरित्। अयम् अङ्कः मदीये करतले यः राराजते चैत्रभाद्रपदमासयोः 2080 विक्रमसंवति वा प्राकाश्यं गमितः। क्रिश्चियन पंचांगानुसारेण एप्रिल सेप्टेम्बर मासयोः 23 वर्षे एप्रिल 2023 एप्रिल सेप्टेम्बर 2023 इति प्रकाशनतिथिरेतस्य वर्तते। स्वतन्त्रतायाः अमृतमहोत्सवावसरे कथासरित् तरंगोऽयम् उन्मेषं गमितः। अत्र स्वाधीनता संग्राम विषयिण्यः कथाः विलसन्ति। कथासरित् पत्रिकायां प्रत्यङ्कं प्रतितरङ्गं वा काचन सुनियोजिता प्रणाली ऊरीक्रियते। सुनियोजितं विन्यासः सामग्र्याः भवति। प्रत्यङ्कं ये महनीयाः पुरातनाः साहित्यकाराः अर्वाचीनकाले संजाताः तेषां संग्रहणीया रचनाः प्रत्यङ्कं काश्चन प्रकाश्यन्ते। अनन्तरं च भारतीयभाषाणाम् उत्कृष्टसाहित्यात् अनुवादाः अवश्यं प्रकाश्यन्ते। नवीनपुस्तकानां समीक्षा प्रकाश्यन्ते। स्थायीस्तम्भाः सन्ति लेखकवीति प्रच्छदपरिचितिः स्वामित्वपत्रकम् इत्यादयः। इति सर्वाङ्गरमणीया भवन्ति कथासरित् पत्रिकायास्तरङ्गाः। सम्पादकीयं तु अवश्यमेव पठनीयं भवत्येव प्रत्यङ्कं प्रतितरङ्गं वा। अत्र भट्ट मथुरानाथ शास्त्री मंजुनाथः, यः वस्तुतः पितामहः वर्तते आधुनिक संस्कृत साहित्यस्य, तस्य 10 कथाः स्वातंत्र्य संग्राम विषयकाः भारतीय स्वतंत्रता संग्राम विषयिण्यः अत्र पुरा कदाचित् लिखिताः 100 वर्षाणि पुरातन्यः कथाः यतः सन्ति प्रायशः। ता कथा अत्र अत्यन्तमेव संग्रहणीया रमणीया।
कथा अत्र संकलिताः सन्ति। भट्टमथुरानाथ शास्त्रिणः या गद्यशैली वर्तते अत्यन्तमेव रोचिष्णुता प्रभविष्णुता तस्य गद्ये भवति। नर्मः व्यङ्ग्यं तत्र यथा भाभासते तेन गद्यसाहित्यस्य अनुपमो कश्चन विच्छित्तिविशेषः प्रकटीक्रियते भट्टमथुरानाथशास्त्रिणः। अनन्तरं स्वतन्त्रतासङ्ग्रामे संस्कृतयोद्धारः सन्ति। तेषु त्रयाणाम् अत्र परिचयः प्रदत्तः। श्री अरविन्दः, हरिदत्तपालीवालः, पण्डिताक्षमारावः, आजादः, चन्द्रशेखरः। एते सर्वेपि संस्कृतज्ञाः। हरिदत्तपालीवालः संस्कृतपण्डितः, कविश्च वर्तते, क्रान्तिकारी कविर्वर्तते हरिदत्तपालीवालः। निर्भयः इति उपनाम साहित्यिकं नाम तस्य अत्र न प्रकाशितं। तस्य विषये मया बहुशः चर्चा कृता क्रियते च। पण्डिताक्षमाराव विषये तु अधिकं किम् उच्येत, बहुशः मया असकृत्वा सा स्मर्यते। युगप्रवर्तका युगप्रवर्तिनी वर्तते आधुनिकसंस्कृतसाहित्ये इति एतेषां परिचयः अत्र प्रदत्तः। चतुर्णामपि क्रान्तदर्शिणां स्वातन्त्र्ययोद्धॄणाम् अनन्तरं च स्वाधीनतासङ्ग्रामम् अधिकृत्य कथा अत्र समुपनिबद्धाः सन्ति। प्रायशः 18 कथाः अत्र सङ्कलिताः सन्ति। नारायणदासस्य कथाद्वयं, रुविनायकस्य, वनमाली विश्वालस्य, शिवप्रसादभारद्वाजस्य, केशवचन्द्रदासस्य, सुकान्तसेनापतेः, प्रवीणपण्ड्यावर्यस्य, ऋषिराजजानीवर्यस्य, हेमचन्द्रबेलवालस्य कथाः अत्र सङ्कलिताः सन्ति। नारायणदासस्य कथानां संख्या भूयसी वर्तते। प्रायशः 5 कथा एतस्य तद्विरचिताः वा अत्र सङ्कलिताः। पूर्णचन्द्रोपाध्यायोऽपि कथा प्रणयने प्रावीण्यं प्रकुटीकुरुते। पद्मिनीम् अधिकृत्य तस्य कथा वर्तते। रुरुकुमारमहापात्रस्य पृथ्वीसिंहम् अधिकृत्य कथा वर्तते। सर्वाः अपि कथाः पठनीयाः सन्ति। अनुदितकथा इति यः खण्डः वर्तते तत्र 6 कथाः सङ्कलिताः सन्ति। प्रतिभा रायवर्या उडिया उत्कलभाषायाः सुविदिता साहित्यकर्त्री वर्तते, कथाकर्त्री वर्तते। गान्धी उवाच इति कथा तस्याः वर्तते। भगीरथिर्नन्दः अनुवादे अनेन अनितरसाधारणी नैपुणी प्रकटीकृता। पूर्वमपि प्रतिभा रायवर्यायाः याज्ञसेनी इति उपन्यासः, रमाकान्तरथस्य काव्यानि च अनेन, अनेकाश्च अन्याः कथाः अनेन उत्कलभाषातः संस्कृते अनुदिताः। संस्कृतं यादृशम् अस्य वर्तते, गद्ये यादृशः अधिकारः अस्य वर्तते, प्रौढिः वर्तते अस्य गद्ये, तत्सर्वं स्मरणीयं वर्तते। भागीरथिनो नन्दस्य वा चन्द्रधर शर्मा गुलेरी वर्यस्य उसने कहा था इति कथायाः अनुवादः। इयमपि कथा अत्यन्तमेव रमणीया वर्तते, मार्मिकी कथा वर्तते, अजरा अमरा च कथा इयं वर्तते विश्वसाहित्यस्य इति वक्तुं शक्यते। चन्द्रधर शर्मा गुलेरी वर्यस्य अयमपि संस्कृतपण्डितः वर्तते, किन्तु हिन्दीभाषायां तेन उसने कहा था इति शीर्षकेण या कथा प्रणीता सा कथा भारतीयसाहित्ये अत्यन्तमेव महीयते। नारायणदत्तमिश्रेण तस्याः कथायाः संस्कृते अनुवादः कृतः। अहं स्मरामि यत् अस्याः कथायाः पूर्वमपि क्वचित् अनुवादो मया संस्कृते पठितः। सदाकत हसन मंटो महान् कथाकारः उर्दू साहित्यस्य वर्तते। कथायाः रचना कथं क्रियते इति मंटो महोदयस्य कथाः पाठं पाठं शिक्षा ग्रहीतुं शक्यते। कथायाः मास्टरः वर्तते, प्रवीणः वर्तते कथा निबन्धने। टोबा टेक्सिंग इति तस्य अत्यन्तमेव प्रसिद्धा कथा वर्तते, मार्मिकी कथा वर्तते। बाष्पाविलं विदधति जनं
इयं कथा काचन विडंबना निर्ममतया उद्घाटिता। स्वातन्त्र्यप्राप्तेरनन्तरं याः विडम्बनाः घटिताः भवन्ति सा मण्टोवर्येण समुद्घाटिता। ताः विडम्बनाः समुद्घाटिताः मुंशी प्रेमचन्द्रस्य मम प्रिया मातृभूमि इति या कथा वर्तते संस्कृते अनुवादः वा तस्य इति शीर्षकेण या विहिता यदुवीरस्वरूपेण तस्य अनुसर्जनं कृतं। कल्किः इति हम यथा जाने तमिल भाषायाः अत्यन्तमेव प्रसिद्धः कथाकारः। तस्य हिमशैलः मम शैलः पिता पुत्रश्च इति कथाद्वयम् अत्र अनुदितं राराजते। नारायणदासकृतिषु देशात्मबोधः इति शीर्षकेण लेखोऽपि यत्र समीक्षायने वर्तते। इति स्वतन्त्रतासङ्ग्रामे संस्कृतभाषायाः अनितरसाधारणम् अवदानं प्रकटीकुर्वाणः तरङ्गोऽयं समुच्चलति कथा सरित्पत्रिकायाः अयं 37तमस्तरङ्गः। तदनन्तरम् 38तमस्तरङ्गोऽपि सम्प्राप्तः। अयं तरङ्गः आश्वयुज फाल्गुनमासयोः 80-द्विसहस्रतमे विक्रमसंवत्सरे प्रकाशितः। अक्टोबर मार्च मासयोः 24-विंशतिशततमवर्षे वा अयं प्रकाशितः। अत्र काचन योजना सुनिबद्धा सुविचारिता यथा पूर्वं द्रष्टुं शक्यते। कोरोना काले यादृशं जीवनं विसंष्ठुलं जातम् और यादृश्यश्च मार्मिक्यः संवेदनाः प्रकटीभूताः। तासां संवेदनानां तस्यास्य विसंष्ठुलतायाः तस्याः निर्वासनानुभूतेः चित्रणं कुर्वाणाः कथाः रुचिकर्यः कथाः अत्र संकलिताः सन्ति। अत्र पुनः प्रसंगे ये महनीयाः कथाकाराः विगत संततेः सन्ति, ओल्ड जनरेशन कथाः ये सन्ति, तेषां तिस्रः कथाः सन्ति। वनवारीलाल गौडस्य द्वे कथे, शिवप्रसाद भरद्वाजस्तु कश्चन अत्यन्तमेव कुशलः निबन्धकारः, गद्यकारः, नाट्यकारः वर्तते। आधुनिकसंस्कृतसाहित्ये महान् हस्ताक्षरः वर्तते शिवप्रसाद भारद्वाजः। तस्य इयं सुमङ्गली वधूः, तथैव च बनवारीलाल गौडस्य द्वे कथे। अनन्तरं च HR विश्वास महोदयः संस्कृतकथानिकायाः क्षेत्रे महनीयं नाम तस्य वर्तते। इन्द्रजालम् इति कथा एतस्य वर्तते। कार्यस्थ्य जीवनं प्रायशः विषयीकुरुते HR विश्वासवर्यः स्वकीयासु कथासु। दाम्पत्य जीवनस्य उच्चावचाः प्रवाहाः अस्याः कथा सरित्सु अस्माभिः अवलोक्यन्ते। दम्पत्योः नर्मालापाः, भार्यायाः उपालम्बाः अस्य कथासु पदं लभन्ते। नगराणां जीवनं प्रायशः अयं विषयीकरोति। आधुनिक महानगरजीवनं नगरजीवनं वा विषयीकरोति। मध्यमवर्गस्य जीवनं निरूपयति। अत्र सर्वासु कथासु प्रायशः HR विश्वासस्य दैनन्दिनजीवनस्य याः घटनाः भवन्ति ताः निरूप्यन्ते, किन्तु तासां परिणतिं यथा असौ प्रदर्शयति तेन कथायाः चमत्कारः अनुभूयते। अत्र कोरोना काले यदा सामग्रीणाम् अभावः संजायते तदा गृहिणी प्रतीक्षते आम्रवृक्षस्य अम्लं मधुरं च आम्रफलं लभ्येत, किन्तु यस्मिन् आम्रफले तस्याः दृष्टिर्वर्तते तदेव फलं कश्चन चुचोर
केनचित् चोरितं गृहीतु कुपिता पतिं वारं वारम् उपालभते प्रतिवेशिन्या कलहायते प्रतिवेशिन्याः नामापि उभाभ्यामपि दंपतीभ्यां ताटका इति विहितं तया ताटकया इयं गृहिणी कलहायते नायिका वा कलहायते अनन्तरं च सैव ताटका कथम् अन्यद्रूपं प्रकटीकरोति सा आम्रफलानां संपूर्णं भाजनमेव परस्तात् एकस्मिन् दिने स्वग्रामात् प्रतिनिवृत्ता प्रेषयति इति कीदृशी सहानुभूति कीदृशी मानवता जागर्ति कोरोना काले एतादृशी एव कथा हर्षदेव माधवस्य वर्तते परिवर्तितं विश्वं हर्षदेव माधवस्य लेखनी तु सदैव मर्म स्पृशति जीवनस्य मर्म उद्घाटयति यद्वयं नैव विलोकयामः तदयं कविः सूक्ष्मेक्षिकया उद्घाटयति द्वे कथे एतस्य अत्र प्रकाशिते वर्तेते कोरोना महामारी काले एकान्तवासस्य निर्वासनस्य या दारुणा अनुभूतिर्भवति तामसौ समर्म दारणं समुद्घाटयति रम्या इति कथायां हर्षदेव माधव प्रणीतायाम् अत्रापि दम्पत्योः गार्हस्थ्यं कलहः न विवाहितयोः दम्पत्योरपि यदा उद्योगः उज्झितः बहवः जनाः कोरोना महामारी काले सेवातः पृथक् कृताः ते कथं जीवन्ति इति काश्चन अत्यन्तमेव विडम्बना समुद्भूता संजाता वा भारतीय मध्यम वर्ग जनानां निम्न वर्ग जनानां जीवने बहवः मृताः किन्तु बहवः जीविकोपार्जना भावात् मृताः एतादृशः विपर्ययः जायते अन्योः जीवनेऽपि रम्येति कथायां यौ दंपती वर्तते नवविवाहितौ अपि कलहायेते द्वन्द्वः भवति अत्र मोक्षः भवेत् डैवर्स् स्वीकर्तव्यम् इति निश्चयेन न्यायालयम् उभौ प्राप्नुतः किन्तु न्यायालये गत्वा यद्दृश्यं तौ अवलोकयतः तेन तत्कालं चित्तपरिवर्तनं जायते इति सहसा कथं समग्रं दृश्यपटं परिवर्तते कथं मनुष्यः कदाचित् सहसा असुरायते सैव मनुष्यः कथं सर्वथा सज्जनायते हृदि गतं कुसुमकोमलं भावम् असौ पुनरपि प्रकटीकरोति कोरोना काले ये वज्राघाताः पुरुषैः सोढाः तेन वज्रमयं हृदयं क्वचित् तेषां जातं पुरुषस्य दम्भः पत्नी किञ्चित् कार्यं लब्धवती उद्योगं लब्धवती अयं च उद्योगविहीनः अयं पतिः नैव सहते तस्य यः दर्पः मिथ्या दम्भो वा वर्तते तेन कलहः संजायते सहसा मोहभङ्गस्तस्य संजायते अस्य पत्युः इति मार्मिकी कथा वर्तते अन्येषामपि कथा अत्र अत्यन्तमेव हृद्याः निर्वद्याः सन्ति प्रवीणपण्ड्या वर्यस्य कथाद्वयं पूर्णचन्द्र उपाध्यायस्य राघवेन्द्रभट्टस्य कथासरित्पत्रिकायाः अयं विशेषः वर्तते यद् अनेन नवीनाः लेखकाः समुत्पादिताः ये युवानः सन्ति संस्कृते ये चेष्टमानाः सन्ति संस्कृते किञ्चित् किञ्चित् प्रणयितुं रचयितुं वा येषां चेतसि कण्डूतिर्भवति लेखिन्यां वा कण्डूतिर्भवति ते अनया पत्रिकया प्रोत्साहिताः तेऽपि कथं प्रौढिमानं भजेयुः इति तादृशः प्रयासः कृतः संस्कृतसेवापरायणस्य नारायणदासस्य यावती प्रशंसा क्रियेत तावती एव स्वल्पा वस्तुतः वर्तते अयं भगीरथः कश्चन वर्तते
येन संस्कृत भागीरथी पुनरपि कथा सरिद्रूपेण समवतारिता। अत्र शावेरी पुरकायस्थः प्रेमानंद सरकारः राघवेंद्र भट्टः इति बहूनां नवोदितानामपि कथाः संकलिताः सन्ति। स्मृति कथा अपि वर्तते, संस्मरणं वर्तते, संस्मरणद्वयम् अत्र वर्तते, मार्मिकं संस्मरणद्वयं वर्तते। बालकथाः प्रायशः प्रतितरङ्गं बालसाहित्यम् अपि प्रकाशयति पत्रिकेयं। तत्र 6 बालकथाः सन्ति। एका बालकथा विद्या महाजनवर्यायाः वर्तते, अन्याश्च 5 बालकथाः रविनायकस्य सन्ति। अनूदित कथा खंडे पुटिया पीरा इति शीर्षकेण हरिप्रकाश राठी वर्यस्य हिंदी कथा अनुदिता पूर्णचंद्र उपाध्यायेन। के मुंशी वर्यस्य कृष्णावतार इति उपन्यासः धारावाहिकक्रमेण कथासरित् पत्रिकायां प्राकाश्यं याति। नैकाः महत्यः रचनाः भारतीय भाषाणां साहित्यस्य कथासरिति धारावाहिकक्रमेण प्राकाश्यं नीताः। वैदेशिक साहित्यस्यापि एवमेव प्रकाशनं कथासरिति नैकथा कृतम् इति सर्वथा पत्रिकेयं स्पृहणीया खलु वर्तते। बह्व्यः अनुसन्धानपत्रिकाः नवीनाः अपि निर्गताः सन्ति संस्कृते। पुरातन्याः याः पत्रिकाः सन्ति तास्तु प्रकाश्यन्ते एव। सागरिका त्रैमासिकी प्रकाश्यते, सरस्वती सुषमा प्रकाश्यते, केन्द्रीय संस्कृत विश्वविद्यालयस्य शोधपत्रिका प्रकाश्यते, केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रतिपरिसरं शोधपत्रिकाः प्रकाश्यन्ते। 14 परिसराः सन्ति एतस्य विश्वविद्यालयस्य। प्रायशः सर्वेभ्यः परिसरेभ्यः शोधपत्रिकाः प्रकाश्यन्ते। एका शोधपत्रिका मम करतलयोः भासते। वयम् इति नाम वर्तते पत्रिकायाः, शोभनं नाम वर्तते। रचना परंपरा गवेषणा धारिता पत्रिकेयं वर्तते। जगद्गुरु रामानंदाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य त्रैभाषिकी षाण्मासिकी शोधपत्रिकेयं वर्तते। अस्याः पत्रिकायाः संयुक्ताङ्कः 34तमः 35तमश्च अंकः संयुक्तरूपेण प्रकाशितः। मया समधिगतः अत्यन्तम् अध्यवसायेन निष्ठया परिशुद्ध रूपेण सर्वापि पत्रिकाः याः मया संस्कृत निबद्धाः पत्रिकाः प्राप्यन्ते ताः सम्प्रति प्रकाश्यन्ते इति महान् हर्षस्य विषयः। क्वचित् 40 वर्षाणि पूर्वं 50 वर्षाणि पूर्वं या बह्व्यः पत्रिकाः प्राप्यन्ते स्म तासु मुद्रणा शुद्धया भवन्ति स्म। यतोहि तदानीन्तने काले लेटर मुद्रणालयः भवति। प्रत्यक्षरम् अक्षरसंयोजनं विधाय पत्रिकाः तैस्तपस्विभिः सम्पादकैः प्रकाशिताः। अप्पा शास्त्री वा स्यात्, रुद्रदेव त्रिपाठी वा स्यात्, मालवमयूर सम्पादकः, कस्मिंश्चित् अति लघुनि ग्रामे निवसन् सम्पादकः तस्मिन्नेव ग्रामे कथम् मुद्रणालये मुद्रापयति पत्रिकां। एतादृशी तपस्या, एतादृशं तपः तेन सारस्वतपर्यायै विधीयते। इदानीं तादृशी असुविधा नास्ति, महत् सौकर्यं सञ्जातम्। इयं या पत्रिका वर्तते वयम् इति नाम्नि, तस्याः प्रधानसम्पादकः सम्प्रति वर्तते रामसेवक दुबे, यः कुलपतिपदम् अलङ्करोति, सर्वथा अलङ्करोति। राजस्थान संस्कृत विश्वविद्यालयस्य निदेशकः राजधर मिश्रः, अनुसन्धानकेन्द्रस्य निदेशकः यः वर्तते सोऽपि सम्पादकः वर्तते। महेश शर्मा, शास्त्री कौशलेन्द्र दासः, अयं
प्रकाण्डपण्डितः वर्तते, असौ सम्पादकः वर्तते, महदुद्यमः अतिमहान् उद्यमः अस्य वर्तते। कौशलेन्द्र दासवर्यस्य महेशशर्मा इति नामधेयस्य वा सह संपादकौ स्तः सन्दीपजोशी देवेन्द्रकुमारः, प्रबन्धसम्पादकः प्रियव्रत सिंह चारणः वर्तते, यः कुलसचिवः वर्तते। जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य इयं षाण्मासिकी शोधपत्रिका रचनाधारिता शोधपत्रिका वा वर्तते। अत्र जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयः आशी प्रदानेन उपकृतः स्वामी श्री नारायणदास जी महाराज वर्येण अत्र च संस्कृते निबद्धाः शोधलेखाः सन्ति 10 प्रायाः। तत्र तद्धिताधिकारीय प्रकृति प्रत्ययोरर्थस्य च विश्लेषणम् इति विष्णुकान्तपाण्डेयस्य लेखः। विष्णुकान्तपाण्डेयः महान् वैयाकरणः वर्तते। राष्ट्रीय संस्कृत संस्थानस्य पूर्वम् अभिहितस्य सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरमयं सेवते। रमाकान्तपाण्डेयस्य लेखः वर्तते प्रतिभिज्ञा दर्शनस्य समाजोपयोगिता इति शीर्षकेण। अयमपि शास्त्रज्ञः महान् पण्डितः साम्प्रतिकस्य कालस्य वर्तते। एवमेव विज्ञानां शास्त्रज्ञानां शोधलेखाः संस्कृतोपनिबद्धाः अत्र सन्ति। अन्ये च लेखाः हिंदी भाषायां सन्ति। गुलाब कोठारी वर्यस्य अन्न का विज्ञान इति लेखः, संस्कारं नामकरणं निष्क्रमणं समावर्तनं च अधिकृत्य महेशशर्मणः शास्त्री कौशलेन्द्र दासस्य वा लेखः। नाट्यशास्त्रे औचित्यम् इति शीर्षकेण एकतायाः शर्मवर्यायाः लेखो वा वर्तते। संस्कृतवाङ्मये सैन्यसमीक्षणम् इति मिलिट्री साइंस इति विज्ञानम् अधिकृत्य लेखः वर्तते। अत्र मधुबाला शर्मवर्यायाः इति 34 लेखाः। आङ्ग्लभाषायाम् एक एव लेखः वर्तते। शिष्टाः लेखाः हिंदी भाषायाम् इति रमणीयं संयोजनं वर्तते। सामग्री उपादेया वर्तते अस्याः पत्रिकायाः इति जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालयस्य इयं पत्रिका वर्तते। अन्या शोधपत्रिका मया समधिगता वर्तते। सापि अन्यस्य संस्कृत विश्वविद्यालयस्यैव शोधपत्रिका वर्तते। पाणिनीया इति नाम्ना प्रथितेयं पत्रिका वर्तते। त्रैमासिक सान्दर्भिक पुनरीक्षित शोधपत्रिका वर्तते। रिव्यूड रिसर्च जर्नल इति माहात्म्यम् एतस्य वर्तते। पत्रिकायाः महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालयः अस्य प्रकाशकः वर्तते। विषये यादृशी रुचिकरी सामग्री अत्र स्थापिता वर्तते। अयमङ्कः पूर्वकुलपतेः कुलगुरोः, इदानीं तु कुलपतिर्न भवति, कुलगुरुर्भवति, पूर्वकुलगुरोः विजयकुमारस्य प्रधानसम्पादकत्वे प्रकाशितः। तत्र प्रबन्धसम्पादकः तुलसीदासपरोहावर्यः वर्तते। सम्पादकः संकल्पमिश्रो वर्तते। सह संपादकः अखिलेश कुमार द्विवेदी। डॉक्टर सर्वेपि डॉक्टर पदभाजः सन्ति। शुभम शर्मा, पूजा मनमोहनोपाध्याय, उपेन्द्र भार्गव इति 4 सहसम्पादकाः। सदस्यता शुल्कम् एतस्याः पत्रिकायाः 3,000 रूप्यकाणि वार्षिकं वर्तते। प्रत्यङ्कं मूल्यं 25,700 वर्तते इति एतादृशी पत्रिकायं वर्तते। अत्र संस्कृत प्रभागे 5 लेखाः सन्ति। सरस्वती कंठावरणे न्याय वैशेषिक दर्शन दिशा अभाव पदार्थ निरूपणम् इति शीर्षकेण उज्ज्वलदासस्य
अपत्य प्रत्ययार्थ विमर्शा इति शीर्षकेण सैकत मोहान्तस्य पारंपरिकम अनुसंधानम इति रीतिशास्त्रीयं समीक्षणं रूपावर्यायाः इति लेखः मुखं व्याकरणं स्मृतम् इति शीर्षकेण गिरिजावर्यायाः वेदे नारीणाम् आदर्शचरित्रस्य अद्यत्वे आवश्यकता इति शीर्षकेण चारुमिश्रायाः एते पञ्चलेखाः संस्कृते अन्ये च लेखाः हिंदी भाषोपनिबद्धाः अत्र सन्ति। केचन लेखाः भाषा विज्ञान विषयकाः सन्ति, केचन लेखाः आचारदर्शन विषयकाः सन्ति, केचन योगाभ्यास विषयकाः सन्ति, केचन उपनिषद विषयकाः सन्ति इति हेलाराज टीकाम् अधिकृत्यापि विकासशर्मणः लेखः वर्तते। इति विषयाणां वैविध्यं वर्तते नानादिक्षु। अस्माकं ये युव शोधकर्तारः सन्ति ते प्रवर्तन्ते। अत्र आङ्ग्लप्रभागेऽपि पञ्चलेखाः सन्ति इति स्वागतार्हः विषयः वर्तते। प्रायशः त्रयः जनाः एकस्य लेखस्य प्रणेतारः भवन्ति। पत्रिकेयम् अनुसंधान दिशि अत्यन्तमेव स्वागतार्हः पदक्षेपः वर्तते। संस्कृतभारती इति पत्रिका प्रायशः 75 वर्षेभ्यः अनवरतं प्रकाशमाना। तस्याः अङ्कद्वयं मम करतलयोर्वा विलसति। प्रथमः अङ्कः जून मासस्य अस्यैव एषमः जून मासस्य अस्य वर्षस्य जून मासस्य अङ्कः अयं वर्तते। अयं 75-तमस्य वर्षस्य अष्टमः अङ्कः वर्तते। 80-2000 वैक्रमाब्दस्य ज्येष्ठमासे अयं प्रकाशं गमितः। पत्रिकायाः सम्पादकः वर्तते आचार्यवर्यः श्रीकृष्णशर्मा। अत्यन्तमेव योग्यः पण्डितः वर्तते। व्याकरणे साहित्यशास्त्रे च नदीष्णः। प्रबन्धसम्पादकः सुदामा शर्मा वर्तते। सम्पादकौ सुरेन्द्रकुमार शर्मा, शिवशरणनाथ त्रिपाठी च वर्तेते। सहायकसम्पादकवर्या स्नेहलता शर्मा वर्तते। भारतीय संस्कृत प्रचार संस्थानाध्यक्षः बनवारीलाल गौड़वर्यः संपादक मंडले राराजते। भारती मासिकी पत्रिका इयं वर्तते। महनीया पत्रिका इयं वर्तते। कलानाथ शास्त्री वर्यः इदानीं प्रातस्मरणीयः सञ्जातः। महांस्तस्य उद्योगः अस्याः पत्रिकायाः सातत्ये संपादने च अभवत्। अत्र सामयिकाः लेखाः प्रायशः संस्कृतभारती पत्रिकायां भवन्ति। आयुर्वेदस्तम्भः अत्र वर्तते। बनवारीलाल गौड़वर्यः तत्र लेखकः वर्तते। अत्र राजेश्वरी भट्ट महोदया प्रत्यङ्कं नारीस्तम्भं प्रणयति। युवानोऽपि लेखकाः साहित्यकाराः अत्र पदं लभन्ते। हर्षदेव माधव सदृशाः प्रौढाः साहित्यकाराः अपि प्रायशः भारती पत्रिकायाः कृते रचनाः प्रेषयन्ति। इति सर्वाङ्गरमणीयं पत्रिका वर्तते। अस्याः कलेवरोऽपि रमणीयः, सज्जा रमणीया भवति, सामग्री रुचिकरी भवति। सर्वथा पठनीया भवति। प्रत्यङ्कं पठनीयं भवति। प्रत्यङ्कं किमपि पठनीयम् अवश्यमेव भवति। भारती पत्रिकायां विशिष्य कलानाथशास्त्रीवर्याः नूतनप्रकाशनानि अधिकृत्य यत् लिखन्ति स्म तद्मया इदं प्रथमतया पठ्यते स्म। भारती पत्रिकायाः तेषां परम्परा रक्षणीया।
अभिराज राजेंद्र मिश्रस्य पृथुवंशम् इति महाकाव्यं धारावाहिकक्रमेण अत्र अस्यां पत्रिकायां प्रकाश्यते। अयम् अगस्त मासस्य अङ्कः वर्तते एषमः। तत्र अष्टमः सर्गः पृथुवंश महाकाव्यस्य प्राकाश्यं गमितः अन्या अपि या सामग्री वर्तते सर्वथा स्वागतार्हा वर्तते। एका पत्रिका वार्तापत्रिका अपि प्रवृत्तिरिति शीर्षकेण विशालाकृतिः इयं पत्रिका संवलब्धा। अयं दीक्षान्तस्मारोह विशेषाङ्कः अस्याः पत्रिकायाः वर्तते। इयमपि पत्रिका जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य वर्तते। न्यूज़ लेटर इति वार्तापत्रिकेयं वर्तते। ये संस्कृत विश्वविद्यालयाः सन्ति ते शोधपत्रिकाः प्रकाशयन्ति, अनन्तरं च वार्तापत्रिकां पृथक्तया प्रकाशयन्ति। अहं यदा राष्ट्रीय संस्कृत संस्थानस्य कुलपतिरभवं तदा संस्कृतवार्तेति नाम्ना संस्कृतवार्तापत्रिका मया ततः प्रारब्धा। सा पत्रिका 5 वर्षाणि यावदहं कुलपतिपदं सेवे स्म। तावत् कालं नियमितं प्रकाशिता इदानीमपि प्रचलति इति महान् हर्षस्य विषयः वर्तते। प्रवृत्तिरिति पत्रिकेयं वर्तते। राजस्थान संस्कृत विश्वविद्यालयस्य अयम् अङ्कः एषमः एप्रिल् मासस्य वर्तते। 17तमे दिने एप्रिल् मासे प्रकाश्यते प्राकाश्यं गमितः। अत्र दीक्षान्तमहोत्सवः यः सञ्जातः विश्वविद्यालयस्य तस्य निखिलापि वार्ता प्रकाशिता। हिंदी भाषायामपि अत्र प्रवृत्तिः संसूच्यते। संस्कृतेपि अत्र टिप्पण्यः सन्ति इति संस्कृतविश्वविद्यालयस्य विषये सूचनाधिगमाय सर्वथा उपादेया इयं पत्रिका वर्तते इति एतावदेव उक्त्वा अत्र मया विरम्यते। सर्वेभ्यः धन्यवादाः।